ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां पाणिनिमतानुरोधेन प्रथमायाः अर्थः चिन्त्यमानः आसीत्। तत्र प्रथमायाः साधुत्वमात्रार्थकत्वम् इत्येवम्। अतः तत्र कश्चिदर्थः एव प्रथमविभक्तेर्न वर्तते। अतः द्वितीयादिसाधारण्येन विभक्त्यर्थानां भावनां प्रति प्रकारत्वम् इति नियमः भग्नः भवेत् किल इत्यादि विचारः जायमानः आसीत्। तत्र व्याख्यानं नैयायिकः पर्यनुयुङ्क्ते न चेति। नैयायिकानां प्रश्नः एवमपि न च एवमपि तस्य इत्येवम्। एवमपि नाम अवैरूप्याय प्रातिपदिकार्थांशेऽपि सूत्रस्य शक्यार्थबोधकत्वस्वीकारे। पूर्वं वैयर्थ्याच्च वैरूप्याच्च इत्येवं हेतुद्वयम् उक्तमासीत्। नाम सोजसमोण् इत्यादि सूत्रादिभिरेव विभक्तीनां लाभः साधुत्वार्थत्वेन प्राप्तिरस्ति। पुनः अनेन प्रातिपदिकेनापि यदि बोध्यते तर्हि वैयर्थ्यम्। एवञ्च लिङ्गाद्यंशे प्रातिपदिकार्थ लिङ्गपरिमाण वचनाद्यंशे सूत्रस्य शक्तिग्राहकत्वं प्रातिपदिकार्थांशे तु अनुवादकत्वम् इत्येवं वैरूप्यम् इति पूर्वं दोषः उक्तः आसीत्। अतः अवैरूप्याय तादृशदोषपरिहाराय प्रातिपदिकार्थांशेऽपि सूत्रस्य शक्यार्थबोधकत्वं स्वीक्रियते चेदपि एवमपि शक्यार्थबोधकत्वस्वीकारेऽपि वैरूप्यपरिहारार्थम् एवं स्वीक्रियते चेदपि तस्य प्रातिपदिकेनैव बोधसिद्धेः तस्य प्रातिपदिकार्थत्वेन अभिमतस्य चैत्रमैत्रादेः प्रातिपदिकार्थलिङ्गपरिमाणमित्यत्र प्रातिपदिकार्थत्वेन विवक्षितः चैत्रो वा मैत्रो वा तस्य प्रातिपदिकेनैव बोधसिद्धेः चैत्रमैत्र इत्यादि प्रथमा प्रकृतिरूपप्रातिपदिकेनैव प्रथमायाः प्रकृतिभूत यत् प्रातिपदिकं तेनैव तस्य बोधः सिद्ध्यति चेत् इत्येवम्। बोधसिद्धेः इति प्रकृतिप्रत्ययोः उभयोः अपि एकार्थकत्वादिति भावः। प्रकृतेर्यः अर्थः स एव प्रत्ययस्याप्यर्थः इत्यत्र इति अत्रत्या स्थितिरस्ति। तर्हि प्रकृत्या एव अर्थः लभ्यते पुनः प्रत्ययेन सह अर्थः अनपेक्षतः इत्येवं तदंशे। अतः प्रथमायास्तदंशे साधुत्वार्थमनु तदंशे नाम प्रातिपदिकार्थांशे प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्र इत्यत्र प्रातिपदिकार्थांशे साधुत्वार्थम् अनुवादकतया इति साधुत्वार्थमिति प्रकृत्या लब्धस्य लिङ्गादेर्बोधनाय तदंशे प्रथमायाः शक्तत्वावश्यकत्वेपि प्रातिपदिकार्थांशे अतथात्वात् तस्याः अनुवादकत्वमेव इति भावः। तत्र प्रकृत्या अलब्धस्य इति स्यात् प्रायः। प्रकृत्या अलब्धस्य लिङ्गादेर्बोधनाय तदंशे प्रथमायाः शक्तत्वावश्यकत्वेपि प्रकृत्या लिङ्गादिबोधो न भवति इति कृत्वा तादृशलिङ्गादेर्बोधनाय तदंशे प्रथमायाः शक्तत्वावश्यकत्वमस्ति। तथापि प्रातिपदिकार्थांशे अतथात्वात् प्रकृत्या न लभ्यते इति तु नास्ति। प्रकृत्या प्रातिपदिकार्थांशः लभ्यते अतः तस्याः अनुवादकत्वं तस्याः इत्यपेक्षया नाम प्रथमायाः इत्यपेक्षयति तत्र सूत्रस्य अनुवादकत्वम् इति वक्तव्यम्। अस्तु तस्याः नाम प्रथमायाः इति अत्र स्वीकृत्य वक्तव्यं। वस्तुतः सूत्रमादाय सूत्रस्य अनुवादकत्वं तदंशे युज्यते इत्येव। अनुवादकत्वमेव इति भावः। अतः न प्रथमार्थस्य अन्यत्र प्रकारता इति प्रथमार्थस्य इति एवं च द्वितीयादिसुबर्थसाधारण्येन इत्युक्तम् अयुक्तमेव। पूर्वं तत्र आचार्यैः उक्तं द्वितीयादिसुबर्थसाधारण्येन भावनायामेव प्रकारत्वम् इत्युक्तम्। तत् ग्रन्थकृतां
पूज्यपादानाम् अयुक्तम् इत्येवं नैयायिकानाम् आक्षेपः। तत्र समाधानमुच्यते प्रातिपदिकस्यैवेति। चैत्रः मैत्रः इत्यादौ प्रथमायाः एव चैत्रमैत्रादिर्वाच्यः अर्थः। प्रथमायाः सामान्यार्थकतया तद्विशेषः कः इति विशेषजिज्ञासायां चैत्रादिप्रातिपदिकं तद्विशेष अवगमकतया उपयुज्यते इति। प्रातिपदिकस्यैव प्रथमार्थविशेषतात्पर्यग्राहकत्वाङ्गीकारेण इत्येवमस्ति। अतः प्रथमायाः प्रातिपदिकार्थः एव अर्थः भवतु। प्रातिपदिकार्थः इत्यदि उच्यते तर्हि सामान्यरूपेण अर्थः प्रतीयते। सामान्यस्य विशेषाकाङ्क्षा तु भवत्येव निर्विशेषं न सामान्यम् इत्यादि न्यायेन। अतः विशेषाकाङ्क्षायां सत्यं विशेषः कः इति या जिज्ञासा तद्वारणं प्रातिपदिकेन क्रियते। यतोहि प्रातिपदिकं तत्त्वेन व्यक्ति उपस्थापकमस्ति, तत्त्वेन अर्थोपस्थापकं वर्तते इति कृत्वा विशेषावगमस्तु भवितुमर्हति इत्येव। अतः चैत्रः मैत्रः इत्यादौ प्रथमायाः एव चैत्रमैत्रादिर्वाच्यः अर्थः। प्रथमायाः सामान्यार्थकतया नाम प्रातिपदिकस्य यः अर्थः सः इत्येवं बुध्यते। तादृशप्रातिपदिकार्थविशेषः कः इति तु जिज्ञासायां तत्र चैत्रादिप्रातिपदिकं तद्विशेष अवगमकतया उपयुज्यते इत्येवम्। एवञ्च अन्यत्रापि दृष्टान्तः तस्यापत्यम् इत्यादिवत् सूत्रे प्रातिपदिकार्थग्रहणं चैत्रादीनां सङ्ग्राहकमेव इति भावः। तदाह प्रथमार्थविशेषेति तस्यापत्यम् इत्यादिवत् सूत्रे प्रातिपदिकार्थग्रहणं तत्र तस्य अपत्यम् इत्येवं तच्छब्दः प्रयुक्तः अस्ति। तच्छब्देन इदानीं यत्किञ्चित् चैत्रस्य अपत्यम् इत्येवं तत्र सर्वं गृह्यते। अतः चैत्रस्य अपत्यं मैत्रस्य अपत्यम् इत्येवं तर्हि तत्र इति तद्यथा ग्राहकं भवति अपत्यम् इत्यादि तद् तत्रापि प्रातिपदिकार्थग्रहणं चैत्रादीनां सङ्ग्राहकमेव भवति इति भावः। अतः तत्र श्रमः नास्ति इत्येवम्। व्यापकरूपेण उक्तं चेदपि श्रमः नास्ति। यथा तस्य इत्यनेन व्यापकरूपेण उक्तं चेदपि सङ्ग्रहः भवति तद्वत् अत्रापि सङ्ग्रहः कर्तुं शक्यते। ततः प्रथमार्थविशेष इति मूले प्रथमार्थविशेषतात्पर्यग्राहकत्वाङ्गीकारेण इत्यस्ति। तथा च प्रथमायाः न साधुत्वमात्रार्थता किन्तु चैत्रादिवाचकत्वं तस्याः परन्तु केवलस्य प्रत्ययस्य प्रयोग अनर्हत्वात् तावता चैत्रादिविशेषार्थ अनवगमात् तदर्थं प्रातिपदिकस्य प्रयोगः। तर्हि प्रथमायाः प्रातिपदिकस्य अर्थः सेव अर्थः परन्तु एवञ्च साधुत्वमात्रार्थत्वम् इत्यादिकं न वक्तव्यम्। अर्थः कश्चन अस्माभिः उक्तः अस्ति तर्हि सार्थक्यं वर्तते। साधुत्वमात्रार्थकत्वेन सार्थक्यम् इति न अर्थवत्वेन सार्थक्यं वक्तुं शक्यते इत्येव। अतः चैत्रादिवाचकत्वम् अङ्गीकार्यमेव परन्तु केवलः प्रत्ययः प्रयोक्तुं न शक्यते इति स्थितिः। किञ्च प्रयुज्यते चेदपि विशेषावगमस्तु न भवति। यतोहि सामान्यरूपेण प्रथमा एतद् अर्थम् उपस्थापयति प्रातिपदिकस्य अर्थः इत्येवं सामान्यरूपेण उपस्थापयति। तद्विशेषाकाङ्क्षापूर्णार्थं चैत्रादीनाम् अपेक्षा वर्तते एव इति कृत्वा प्रातिपदिकानाम् अपेक्षा वर्तते एव इति प्रातिपदिकस्य प्रयोगः क्रियते। एवञ्च प्रथमायाः उत्पत्तेः प्राक् चैत्रादिप्रातिपदिकं चैत्राद्यर्थबोधकं तदुत्पत्तेरनन्तरं चैत्राद्यर्थबोधकत्वं तस्याः एव। प्रथमायाः तत्तदर्थवाचकत्वे चैत्रादिप्रातिपदिकं तात्पर्यग्राहकमेव इति भावः। एवं प्रथमोत्पत्तेः पूर्वं नाम प्रथमाविभक्तेः उत्पत्तिः नाम प्रातिपदिकादनन्तरं यत् प्रथमाविभक्तेश्चिन्तनं क्रियते अस्माभिः ततः पूर्वं शुद्धं प्रातिपदिकम् अस्ति इति अवस्थायां तत्र चैत्रादिप्रातिपदिकस्य चैत्राद्यर्थबोधकत्वमेव। यदा तु प्रथमा तत्र प्रयुज्यते
तर्हि चैत्राद्यर्थबोधकत्वं प्रथमाविभक्तेरेव स्वीक्रियते इति। अतः प्रथमायाः एव तत्तदर्थवाचकत्वे चैत्रादि प्रातिपदिकं तात्पर्यग्राहकमेव इति भावः। अतः चैत्रादिप्रातिपदिकानां तात्पर्यग्राहकत्वम् इत्येवम्। प्रथमार्थस्य प्रथमार्थस्य अन्यत्र प्रकारत्वे बाधकाभावादिति प्रथमार्थस्य चैत्रादेः अन्यत्र भावनायां प्रकारत्वे अन्यत्र प्रकारत्वे बाधकाभावः नाम अन्यत्र नाम भावनायाम् इत्येवम् उक्तम्। बाधकाभावादिति तथा च द्वितीयादिसमर्थसाधारण्येन इत्यादिर्मदुक्तिर्युक्तैव इति तात्पर्यम्। द्वितीयादि सर्वसाधारण्येन भावनायामेव अन्वेति इति यत् पूर्वं निरूपितं तद्युज्यते इतरथा नैयायिकोक्तरीत्या प्रथमायाः साधुत्वमात्रार्थकत्वे इतरथा तत्र दोषाः उच्यन्ते त्रयः दोषाः उच्यन्ते तद् इतरथा नाम नैयायिकैः उक्तरीत्या यदि प्रथमायाः साधुत्वार्थकत्वम् इत्यादि स्वीक्रियते चेत् तण्डुलं पचति इत्याद्यनुरोधेन आह सुबर्थप्रकारके इति सुबर्थप्रकारक शाब्दबुद्धित्वावच्छिन्नं प्रति धात्वादिजन्योपस्थितिः विशेषतया कारणमिति कार्यकारणभावे सुप् शब्दे प्रथम भिन्नत्वं तत्र देयं भवेदिति तत्र दोषः उक्तः आसीत् तद् तण्डुलं पचति इत्यादि मनसि निधाय धात्वादीत्यादिपदेन निपाताख्यातयोः ग्रहणं कदाचित् निपात अर्थे कदाचित् आख्यातार्थेऽपि अन्वयः इष्यते अतः प्रथमातिरिक्तत्वेति प्रथमायाः अन्ततः निरर्थकतया तत्र निरुक्तकार्यकारणभावस्य व्यभिचारवारणा च प्रथमातिरिक्तत्वप्रवेशस्य आवश्यकतया तत्स्वीकारे गौरवम् इति भावः। प्रथमातिरिक्तत्वं निवेशनीय प्रथमातिरिक्तत्व अनिवेशे व्यभिचारः स्यात् इति अतः तत्र प्रथमातिरिक्तत्वादिप्रवेशः आवश्यकः तथा सति गौरवं भवति इति प्रथमं दूषणं द्वितीयं गौरवान्तरमुद्भावयति प्रकृत्यर्थस्य प्रत्ययार्थ प्रकारत्वे प्रकृतौ तावत् पुनः प्रथमभिन्नत्वं देयमित्येवं प्रकारत्वे इति घटं घटेन इत्यादौ द्वितीयादीनां कर्मत्वाद्यर्थकतया तत्र प्रकृत्यर्थ अन्वयाय प्रकृत्यर्थप्रकारकशाब्दत्वावच्छिन्नं प्रति विशेषतया प्रत्ययजन्योपस्थितिः कारणमिति कार्यकारणभावः स्वीकार्यः तत्र तादृशस्थले प्रकृत्यर्थनिष्ठप्रकारत इत्यत्र प्रकृतिपदे प्रकृतिपदार्थे किं देयं प्रथमभिन्नत्वम् इत्यादि देयं प्रथमान्ते इति चैत्र इत्यादौ प्रकृतिप्रत्ययोः सत्त्वेपि प्रत्ययस्य अतिरिक्त अर्थ अबोधकत्वात् तत्र निरुक्तकार्यकारणभावस्य व्यभिचारवारणाय प्रथमान्तप्रातिपदिक अतिरिक्तत्वनिवेशे गौरवमिति भावः पुनः तत्रापि पुनः प्रथमान्तप्रातिपदिकातिरिक्तप्रकृत्यर्थ इत्यादि वक्तव्यं गौरवम् तृतीयं दूषणं नैयायिकमते गौरवान्तरं दर्शयति आख्यातादीति अत्र तृतीयम् आख्याताद्यर्थभावनादेः प्रथमार्थं प्रति प्रकारत्वे प्रथमान्तार्थं प्रति प्रकारत्वे व्युत्पत्त्यन्तरकल्पनापत्तेश्चेत् अस्ति आख्यातादिति भावना नाम कृतिः आख्यातार्थकृतिसङ्ख्याप्रकारकबोधे प्रथमार्थोपस्थितिः कारणमिति कार्यकारणभावः स्वीकार्यः तत्र प्रथमायाः निरर्थकतया तत् प्रकृत्यर्थोपस्थितिः कारणम् इति व्युत्पत्त्यन्तरस्वीकारे गौरवम् इत्येवं रीत्या आख्यातार्थ प्रथमान्तार्थं प्रति प्रकारत्वे व्युत्पत्त्यन्तर नाम आख्यातार्थभावना प्रथमान्तार्थं प्रति अन्वेति इति व्युत्पत्त्यन्तरमपि तत्र कल्पनीयम्
एवमुक्तं व्याख्याने प्रथमान्तार्थमिति तत् प्रथमादाः निरर्थकत्वमस्ति। अतः तत् प्रकृत्यर्थ उपस्थितिः इत्येव वक्तव्यं भवति। प्रकृत्यर्थोपस्थितिः कारणमित्यादि व्युत्पत्त्यन्तरस्वीकारः आवश्यकः इति। वस्तुतः मया तु पूर्वं प्राक्कक्षायां मूलव्याख्यानावसरे ईषदन्यथा उक्तमस्ति। तत्र व्याख्याने ईषदन्यथा अस्ति। अस्तु, इत्येवं रूपेण नैयायिकानां मते दोषाः तत्र प्रतिपादिताः वर्तन्ते इति। अग्रे प्रथमायाः प्रातिपदिकार्थत्वम् इति। अतः लाघवात् सुबर्थत्वेन प्रथमार्थस्यापि चैत्रादेः आख्यातार्थभावनायामेव प्रकारतः। एवं दोषाः पूर्वमुक्ताः। तादृशदोषवारणार्थं सुबर्थत्वेन प्रथमार्थस्य यथा अन्ये सुबर्थाः लिङ्गसङ्ख्याव्यतिरिक्ताः अन्ये सुबर्थाः भावनायां प्रकारत्वेन अन्वयं प्राप्नुवन्ति, तथा प्रथमार्थस्यापि चैत्रादेः प्रथमायाः अर्थः चैत्रमैत्रादिः प्रातिपदिकार्थः एव, तस्यापि आख्यातार्थभावनायामेव प्रकारत्वं स्वीकर्तुं शक्यते, अनुपपत्तिर्नास्ति इत्येव इति। अत एव एतादृशे विषये प्रकृत्यर्थस्य चैत्रादेः न प्रथमार्थचैत्रादावन्वयः प्रकृतिप्रत्ययार्थयोर्व्युत्पन्नस्य भेदान्वयस्य बाधात् अभेदान्वयस्य च अव्युत्पन्नत्वात्। अत्र एवम् इदानीं प्रथमार्थस्य चैत्रादेः भावनायां प्रकारत्वम् इत्येवम् अंशः उक्तः, परन्तु इदानीं तत् यथावत् स्वीकर्तुं न शक्यते। यथावत् स्वीकर्तुं न शक्यते, यतोहि यथावत् स्वीकर्तुं न शक्यते इत्यस्य प्रकृत्यर्थः प्रातिपदिकार्थः प्रत्ययार्थे प्रथमार्थे अन्वेति इति वक्तव्यं, परन्तु अन्वयः यदि स्वीक्रियते तर्हि तत्र अभेदः सम्बन्धः स्यात्। अतः एतादृशे विषये प्रकृत्यर्थस्य चैत्रादेः न प्रथमार्थचैत्रादावन्वयः प्रकृत्यर्थस्य प्रत्ययार्थे अन्वयः अत्र स्वीकर्तुं न शक्यते, अनुपपत्तिरस्ति इति। किमर्थं? प्रकृतिप्रत्ययार्थयोः व्युत्पन्नस्य भेदान्वयस्य प्रकृतिप्रत्ययार्थयोः अन्यत्र भेदेन अन्वयः व्युत्पन्नः अस्ति। अन्यत्र भेदेन अन्वयो नाम सामान्यतः कर्मत्वं ग्रामं गच्छति इत्यत्र ग्रामनिष्ठं कर्मत्वम् इत्यादिषु स्थलेषु निष्ठत्वादिसम्बन्धः, तत्र भेदसम्बन्धेनैव अन्वयः उच्यते। इति भेदान्वयस्य नाम प्रकृति व्युत्पन्नस्य भेदान्वयस्य बाधात् भेदान्वयः तत्र बाधितो भवति यदि अभेदान्वयः स्वीक्रियते चेत्। नाम सामान्यतः अन्यत्र सर्वत्रापि निष्ठत्वादिसम्बन्धेन अन्वयः वर्तते, तस्य अत्र बाधः स्यादिति। अतः प्रकृत्यर्थस्य चैत्रादेः प्रत्ययार्थे अन्वयः न स्वीकर्तुं शक्यते इति। अभेदान्वयस्य च अव्युत्पन्नत्वात् इति द्वितीयं दूषणं। किमर्थं द्वितीयं दूषणम् उच्यते इति चेत् तत्र कदाचित् भेदान्वयः व्युत्पन्नः इति पूर्वमुक्तं, प्रकृतिप्रत्ययार्थयोः भेदान्वयः व्युत्पन्नः इति तु इदं तु वक्तुं न शक्यते। किमर्थं? कर्मणि द्वितीया कर्तृकरणयोस्तृतीया इत्यादिषु सूत्रेषु कर्मणि इत्येवं धर्मिनिर्देशः वर्तते इति कृत्वा द्वितीयायाः धर्मी एव अर्थः इत्येवं भाति। तस्मात् तादृशधर्मिरूप अर्थबोधकत्वात् धर्मिरूप अर्थः बुध्यते इति कृत्वा तत्र ग्रामः अपि कर्म, विभक्तेः अर्थः अपि कर्म एव, कर्मणि बोधनीय द्वितीय इत्येव। तर्हि तत्र प्रकृतिप्रत्ययार्थयोः अभेदेनैव अन्वयः वक्तव्यः, भेदेन अन्वयस्तु वक्तुं न शक्यते। सूत्रं यदा चिन्तयामः द्वितीयायाः कर्मणि शक्तिरिति भवति।
तर्हि तत्र भेदान्वयः न व्युत्पन्नः, अपि तु अभेदेनैव अन्वयः व्युत्पन्नः। शेषे षष्ठी इत्यादिषु स्थलेषु तत्र सम्बन्धबोधकत्वमस्ति इति कृत्वा तत्र भेदेन अन्वयः भवतु नाम। द्वितीयान्तादिषु स्थलेषु तत्र अभेदेनैव अन्वयः सूत्रानुसारेण वक्तव्यं। तर्हि भेदान्वयः व्युत्पन्नः इत्येवं कथं वक्तुं शक्यते? अभेदान्वयोऽपि तत्र व्युत्पन्नः एव इति चेत् तत्र उच्यते अभेदान्वयस्य च अव्युत्पन्नत्वात्। अभेदान्वयः न भेदेन अन्वयः व्युत्पन्नः, अभेदेन अन्वयः न व्युत्पन्नः। किमर्थं? यद्यपि कर्मणि द्वितीया इत्यस्ति तथापि भाष्यकृद्भिः तादृशक्रियाकारकयोः सम्बन्धस्य वाचिका भवति इत्युक्तं। नाम विभक्तिः तादृशक्रियाकारकसम्बन्धस्य वाचिका द्वितीयादिर्विभक्तिर्भवति इत्येवम् उक्तम्। तस्मात् तत्र कर्मत्वादिकमेव अर्थः इत्येवम् अवश्यम् अङ्गीकार्यम्। तथा सति तत्र भेदेनैव अन्वयः वक्तव्यः, अभेदेन अन्वयः अव्युत्पन्नो भवति इति। अतः प्रातिपदिकं तत्र प्रथमार्थविशेषतात्पर्यग्राहकमेव, तस्य कश्चन अर्थः। तदर्थः प्रकृत्यर्थे प्रत्ययार्थे अन्वेति इत्यादि नास्ति। प्रथमोपस्थापितस्तु स एव। कः? स एव नाम प्रातिपदिकस्य यः अर्थः, प्रथमा विभक्ति उपस्थापितः यः प्रातिपदिकार्थः, स एव भावनान्वयी आख्यातार्थभावनायाम् अन्वयं प्राप्नोति इति भवतु इत्येवम् अंशः तत्र निरूपितः। प्रथमायाः साधुत्वार्थकत्वे अनेकव्युत्पत्तिकल्पनापत्तेः अतः लाघवात्। एवम् अनेकाः व्युत्पत्तेः कल्पनीयाः स्युः इति कृत्वा लाघवात् एककार्यकारणभावकल्पना लाघवात्। तस्मिन् अंशे लाघवं कार्यकारणभावः एकः एव कल्पनीयः भवति इति कृत्वा लाघवम्। भावनायामेव प्रकारता। यः प्रातिपदिकार्थश्चैत्रादिः स एव इदानीं प्रथमविभक्त्यर्थः सम्पन्नः इति। प्रातिपदिकार्थे एव प्रथमविभक्त्यर्थः सम्पन्नः। अतः इतरसुबर्थसाधारण्येन तस्यापि नाम प्रातिपदिकस्य यः अर्थः सः इदानीं विभक्त्यर्थः सम्पन्नः, तस्यापि भावनायामेव प्रकारता इति वक्तुं शक्यते। ननु घटमित्यादौ प्रकृत्यर्थः धर्मी, प्रत्ययार्थः कर्मत्वादिर्धर्मः। अतः तत्र प्रकृत्यर्थप्रत्ययार्थयोः भेदेन अन्वयः अस्तु नाम चैत्रः इत्यादौ प्रकृतिप्रत्ययार्थयोः एकधर्मिरूपतया तयोरभेदान्वयस्यैव वक्तव्यतया तत्र तव व्युत्पत्त्यन्तरकल्पनापत्तिः इत्यतः अत एवेति। अत एव एतादृशे विषये इत्येवम्। घटम् इत्यस्माद् वैलक्षण्यं वर्तते। घटम् इत्यस्मिन् स्थले प्रकृत्यर्थः धर्मी घटत्वविशिष्टः सामान्यतः अस्मिन् मते जातो शक्तिः इति, परन्तु इदानीं नैयायिकमतम् अभिप्रेत्य उच्यते प्रत्ययार्थः कर्मत्वादिर्धर्मः। अतस्तत्र प्रकृत्यर्थप्रत्ययार्थयोः भेदेन अन्वयः वक्तव्यः। घटशब्दस्य जातिवाचकत्वेपि भेदेनैव अन्वयः इति। तत् चैत्रः इत्यादौ प्रकृतिप्रत्ययार्थयोः एकधर्मिरूपतया प्रकृत्यर्थः यः स एव प्रत्ययार्थः अस्ति। तयोरभेदान्वयस्यैव वक्तव्यत्वम्, अभेदान्वयः एव वक्तव्यः भवति। तथा च तत्र तादृश अभेदान्वये प्रकृतिप्रत्ययार्थयोर्मध्ये अभेदान्वये तव व्युत्पत्त्यन्तरकल्पनापत्तिः इत्येवम्। अन्या काचन व्युत्पत्तिः मीमांसकेनापि कल्पनीया किल इति शङ्कायाम् उच्यते। अत एवेति। एतादृशे विषये प्रकृतिप्रत्ययार्थयोः एकत्वस्थले एतादृशे प्रकृत्यर्थस्य चैत्रादेः प्रत्ययार्थे अभेदेन अन्वयं न स्वीक्रियते। अत एव इत्यस्य अभिप्रायमाह प्रकृतिप्रत्ययार्थयोः इति। अत एव इत्यनेन विवक्षितः अंशः अत्र विव्रियते। प्रकृतिप्रत्ययार्थयोर्व्युत्पन्नस्य भेदेन अन्वयस्य बाधादित्येवम्। अव्युत्पन्नत्वात् अभेदान्वयस्य च अव्युत्पन्नत्वम् इति। ऐन्द्रन्दधि इत्यादावपि तयोर्भेदेनैव अन्वयः द्वितीयाप्रकरणे मूले वक्ष्यते इति। अतः अभेदेन अन्वयः नास्ति, भेदेनैव अन्वयः। अतः प्रातिपदिकं तत्र इत्येवम्। अतः अभेदान्वय अयोगात् तत्र प्रातिपदिकार्थे प्रथमान्तस्थले तत्र प्रातिपदिकार्थे प्रथम वर्तते, तादृशस्थले प्रातिपदिकं प्रथमार्थविशेषतात्पर्यग्राहकमेव भवति इति। प्रथमार्थविशेषे इति प्रातिपदिकार्थे प्रथमायाः विधानेन नियमेन तद्विशेषाकाङ्क्षायाः सत्त्वात् तत् शान्त्यर्थं विशेषसमर्पणाय प्रातिपदिकं तात्पर्यग्राहकम् इति भावः।
यत्र प्रथमा यत्र प्रातिपदिकार्थे विहिता वर्तते तत्र नियमेन विशेषाकाङ्क्षा वर्तते। तादृशविशेषाकाङ्क्षायाः शान्त्यर्थं प्रातिपदिकं तात्पर्यग्राहकं भवति इत्येवं तत्र निरूपणं कर्तुं शक्यते इति। अतः प्रथमोपस्थापितः स एव तु आख्यातार्थभावनान्वयति। प्रथमोपस्थापितः प्रथमया विभक्ति उपस्थापितः स एव चैत्रादिरेव प्रातिपदिकार्थः एव। एवञ्च चैत्रः इत्यादौ प्रकृतिप्रत्ययार्थयोः अन्वयः एव नास्ति। प्रातिपदिकस्य तात्पर्यग्राहकत्वाश्रयणेन प्रथमानाः एव चैत्राद्यर्थकत्वात्। इदानीं चैत्रस्य सुबर्थतया द्वितीयादिसुबर्थसाधारण्येन भावनायामन्वयः निराबाधः इति भावः। इत्येवं रूपेण तत्र अन्वयः कथं भवति इत्याद्यंशः अत्र निरूपितः। मूलं नीलो घटः इत्यत्र बोधवर्णनम्। न चैवम् आख्यातपदाभावे तस्य अनन्वयः। सर्वत्र इदानीं किम् उक्तं, प्रथमास्थले आख्यातार्थेव अन्वयः इत्येवं। प्रथमा विभक्त्युपस्थापितः यः प्रातिपदिकार्थः सः आख्यातार्थेव अन्वयं प्राप्नोति इत्युक्तं। परन्तु सर्वदा प्रथमास्थले आख्यातं भवत्येव इति निर्बन्धो नास्ति। भूतलं घटवत्, नीलो घटः इत्यादिषु स्थलेषु विनैव आख्यातेन प्रयोगाः तत्र दरीदृश्यन्ते। तर्हि तत्र आख्यातार्थ्यन्वयः इत्यद्युच्यते तर्हि अनुपपत्तिर्भवति किल इत्येवं शङ्का। न चैवम् आख्यातपदाभावे तस्य अनन्वयः, तस्य प्रथमार्थस्य अन्वयः न स्यात् किल इति। तत्र उच्यते काष्ठैः ओदनम् इत्यादौ क्रियापद अध्याहारस्य इव नीलो घटः इत्यादावपि अस्तीत्यध्याहारस्य अनुशासनशिष्टतया सुतराम् उपपत्तेः। काष्ठैः ओदनं पचते इति किञ्चित्, काष्ठैः ओदनमित्येवं किञ्चित् वाक्यमस्ति। तत्र काष्ठैः ओदनम् इत्यस्मिन् स्थले तावन्मात्रेण तत्र किं न भवति, निराकाङ्क्षप्रतिपत्तिर्न भवति इत्येतदर्थं तत्र क्रियापदाध्याहारः आवश्यकः, सर्वमतसिद्धः अस्ति। काष्ठैः ओदनं पचति इति अध्याहारः भवत्येव। अतः क्रियापदाध्याहारस्य सर्वमतसिद्धत्वं यथा वर्तते तथा नीलो घटः इत्यादावपि अस्तीत्यध्याहारस्य अनुशासनशिष्टतया सुतरामुपपत्तेः। स्थिर्भवन्ती परः प्रथमपुरुषे सुप्रयुज्यमानोऽप्यस्ति इत्येवम् अयं विचारः पूर्वम् असकृदागतः अस्ति। अतः नीलो घटः इत्यादिषु स्थलेष्वपि यद्यपि वक्त्रा क्रियापदम् आख्यातान्तं किञ्चित् न प्रयुक्तं तथापि तत्र अप्रयुक्तमपि वर्तते इत्येव अङ्गीकार्यम् इत्येवं स्मृतिवशात् अनुशासनवशात् अध्याहारः तत्र आवश्यकः इत्येवम्। अतः अध्याहृते तादृशप्रत्ययार्थे अध्याहृतः यः शब्दः तदीयः यः अर्थः भावना तत्र अन्वयः वक्तुं शक्यते इत्येवम्। तत्र कथं तर्हि अन्वयः नीलो घटः इत्यादिषु स्थलेषु इति उपपाद्यते। नीलपदस्यापि वक्ष्यमाणरीत्या नीलगुणे नीलत्वजातौ वा शक्तस्य लक्षणया लक्षितलक्षणया वा नीलत्वावच्छिन्नगुणविशिष्टद्रव्यपरस्य तात्पर्यग्राहकत्वात्। इदानीं नीलपदस्य वक्ष्यमाणरीत्या नीलगुणे नीलत्वजातौ वा शक्तस्य तत्र मीमांसकानां मतद्वयमस्ति। जगति तले एकमेव रूपं वर्तते, एकमेव नीलरूपं, नीलरूपं चेत् एकमेव, अनन्तरं पीतरूपं चेत् एकमेव इत्येवम् एकः कश्चन पक्षः वर्तते। अतः तत् अनुसृत्य यदि जगति तले एकः एव वर्णः वर्तते, नीलरूपम् एकमेव वर्तते चेत् तत्र आकृत्यधिकरणन्यायस्य अपेक्षैव नास्ति। तत्र जात्यादिकं न वर्तते, शक्त्यानन्त्यं व्यभिचारः, शक्तिव्यभिचारः इत्यादि विषयः इत्यादि तत्र दोषाः न भवन्ति इति कृत्वा गुणे एव शक्तिः स्वीकर्तुं शक्यते। गुणप्रवृत्तिनिमित्तकः शब्दः, तस्मात् गुणे शक्तिः, तस्मात् गुणे शक्तिः इति न, तस्मात् गुणः तत्र बोधनीयः। परन्तु तत्र किमुच्यते, शक्त्यानन्त्यं व्यभिचारादिदोषाः न भवन्ति, जगति तले एकमेव नीलरूपं वर्तते इति कृत्वा अतः नीलगुणे शक्तिरिति उच्यते। तत्र द्वितीयं मतमस्ति, घटे विद्यमानं नीलरूपम् अन्यत्, पटे विद्यमानं नीलरूपम् अन्यत्, एकमेव जगति तले एकमेव नीलरूपम् इत्यादि नास्ति। अस्मिन् पक्षे तु तत्र अनेकानि नीलरूपाणि भवन्ति, व्यक्तयः नाना वर्तन्ते।
तस्मात् तत्र नील रूपे यदि शक्तिः स्वीक्रियते नीलशब्दस्य तथा सति शक्त्यानन्त्यव्यभिचारादिकं भवन्ति दोषाः भवन्ति इति कृत्वा नीलत्वजातौ इत्येवं पक्षद्वयमस्ति मीमांसकानां तत् पक्षद्वयम् अभिप्रेत्य एकमेव नीलरूपं चेत् नीलगुणे शक्तिः अनेकानि नीलरूपाणि चेत् नीलत्वजातौ वा शक्तिः इत्येवम् इति अतः नीलशब्दस्य नीलगुणे वा नीलत्वजातौ वा शक्तिरस्ति परन्तु इदानीम् अत्र घटपदसामानाधिकरण्यं वर्तते इति कृत्वा लक्षणा स्वीक्रियते लक्षणया लक्षितलक्षणया वा यदि नीलगुणे शक्तिः तर्हि लक्षणा तादृशगुणाश्रयः इत्येवं स्वीक्रियते यदि नीलत्वजातौ शक्तिः तर्हि लक्षितलक्षणा तादृशजात्यवच्छिन्ना व्यक्तिः नीलरूपं तद्विशिष्टं द्रव्यम् इत्येवं लक्षितलक्षणा तत्र यथा भ्रमरशब्दस्थले उच्यते भ्रमरशब्दस्थलेन द्विरेफशब्दस्थले यथा उच्यते द्विरेफमित्यस्य लक्षितलक्षणया एतद्बोधकत्वं भ्रमरबोधकत्वं यथा स्वीक्रियते तद्वत् प्रथमतः नीलत्वजातितः व्यक्तिपर्यन्तम् एका लक्षणा व्यक्तितः द्रव्यपर्यन्तम् अपरा लक्षणा इत्येवम् अतः लक्षितलक्षणया प्रथमपक्षमभिप्रेत्य लक्षणा द्वितीयपक्षमभिप्रेत्य लक्षितलक्षणा इत्येवम् अतः तादृशलक्षणया वा लक्षितलक्षणया वा नीलत्वावच्छिन्नगुणविशिष्टद्रव्यपरस्य तात्पर्यग्राहकत्वात् नीलपदस्य नीलत्वावच्छिन्नगुणविशिष्टद्रव्यपरस्य इत्यत्र अन्वयः शक्तस्य इत्येवं सर्वत्र इदं सर्वं सामानाधिकरणेन वर्तते नीलशब्दस्य नीलत्वे वा नीलगुणे वा नीलत्वजातो वा शक्तिरस्ति तथापि लक्षणया वा लक्षितलक्षणया वा नीलत्वावच्छिन्नगुणविशिष्टद्रव्यम् इत्येवम् अर्थः स्वीक्रियते अतः नीलत्वावच्छिन्नगुणविशिष्टद्रव्यम् इति द्रव्यपरस्य तात्पर्यग्राहकत्वात् तर्हि नीलशब्दः नीलत्वावच्छिन्नगुणविशिष्टद्रव्यपरः सन् तात्पर्यग्राहकः भवति अतः तदुत्तरप्रथमोक्तस्य तद्द्रव्यस्यापि न घटेन सह अभेदेन अन्वयः इदानीं तात्पर्यग्राहः यथा पूर्वं सर्वत्र उक्तं प्रातिपदिकं तात्पर्यग्राहकं भवति प्रत्ययेन तत्र विशेषतः अर्थः बुध्यते इति अतः तात्पर्यग्राहकत्वात् तदुत्तरप्रथमोक्तस्य नीलः घटः इत्यत्र नीलशब्दादनन्तरं या प्रथमा वर्तते तस्याः प्रथमायाः नीलत्वावच्छिन्नगुणविशिष्टद्रव्यम् अर्थः इत्येवं तद्द्रव्यस्यापि तदुत्तरप्रथमोक्तं द्रव्यं नाम इदमेव नीलत्वावच्छिन्नगुणविशिष्टं द्रव्यं तद्द्रव्यस्यापि न घटेन सह अभेदेनान्वयो नास्ति किमर्थं तत्र प्रातिपदिक एतत्तु न स्वीक्रियते परस्परमन्वयः कारकाणां परस्परमन्वयः न स्वीक्रियते इति कृत्वा यद्यपि तत्र कारकत्वं नास्ति तथापि कारकाणां नाम तत्र कर्मत्व इत्यादि अत्र तु तथा यद्यपि नास्ति तथापि एककार्यकरणभावः लाघवान् रोधेन कल्पितः तस्य भङ्गः मास्तु इत्येतदर्थं तत्र घटेन सह अभेदान्वयस्तु न स्वीक्रियते अपि तु घटवदेव अस्तीत्याख्यातोपात्तभावनायामेव घटवदेव तत्र अस्तिशब्दः अध्याहर्तव्यः इति पूर्वं निरूपितम् अध्याहृते अस्तिपदार्थे तत्र आख्यातोपात्त आश्रयत्वे सत्ताश्रयत्वम् इति भवति धात्वर्थः सत्ता आख्यातार्थः आश्रयत्वं सत्ताश्रयत्वमिति तत्र आश्रयत्वे घटपदार्थः घटपदार्थो नाम घटपदादनन्तरं या प्रथमा अस्ति तदीयः यः अर्थः सः अन्वेति इति यत् अतः सः दृष्टान्तीकृतः अस्ति घटवदेव अस्तीत्याख्यातोपात्त भावनायामेव अन्वयः यथा घटः भावनायाम् अन्वेति तद्वत् अत्र एतादृशद्रव्यमपि नीलत्वावच्छिन्नगुणविशिष्टद्रव्यं नीलपदोत्तरप्रथमया बुध्यमानं तदपि भावनायामेव अन्वेति इत्येवम् एकव्युत्पत्त्यैव शाब्दबोधोपपत्तेः अन्यथा पुनः पुनः तत्र व्युत्पत्त्यन्तरं कार्यकारणभावान्तरं स्वीकार्यम् इति गौरवं स्यात् तदपेक्षया भावनायामेव अन्वयः उच्यते चेत् वरम् इत्येवम् इतरथा दोषाः उच्यन्ते विशेषणवाचकनामार्थस्य अभेदसम्बन्धेन नामार्थान्तरान्वयकल्पना तत्र नियमेन विशेषणवाचकशब्दः यदि वर्तते तर्हि तदर्थः विशेषणवाचकशब्दार्थस्य अभेदसम्बन्धेन नामार्थान्तरान्वयकल्पना सुन्दरः रामः इत्यत्र सुन्दरशब्दार्थस्य रामे भेदेन अन्वयः वक्तव्यः इत्यत्र पुनः व्युत्पत्त्यन्तरं कल्पनीयं स्यात् विशेषणवाचकनामार्थः सुन्दरः इत्यादि
तस्य अभेदसम्बन्धेन रामे यदि नामार्थान्तरे रामे यद्यन्वयः स्वीक्रियते तर्हि व्युत्पत्त्यन्तरं कल्पनीयं स्यात्। खलु तत्र प्रकृतेऽपि नीलोघटः इत्यत्र नीलपदार्थस्य पुनः नामार्थस्य तत्र भावनायाम् अन्वयम् अनुक्त्वा घटे एव यद्यन्वयः उच्यते तर्हि व्युत्पत्त्यन्तरं कल्पनीयं स्यात्। तदपेक्षया कारकादिसाधारण्येन या व्युत्पत्तिर्वर्तते सैव अत्रापि भवतु। यथा नैयायिकैरुच्यते शाब्दपरामर्शस्थले परामर्शः आवश्यकः तर्हि अन्यत्रापि परामर्शः भवतु इत्येवं तद्वत् द्वितीयादिकारकान्तस्थले सर्वेषां सुबर्थानां लिङ्गसङ्ख्याव्यतिरिक्तानां सुबर्थानां भावनायाम् अन्वयः अपेक्षते तर्हि सुतरां प्रथमास्थलेऽपि तद्भवतु इत्येवम् एवं दूषणमुक्तम्। परन्तु इदानीम् इदम् अन्यथा यत्तुं शक्यते। यतोहि विशेषणविशेष्यभावः यद्यस्ति तर्हि तत्र अभेदसम्बन्धेनैव विशेषणस्य विशेष्यान्वयः वक्तव्यो भवति। अन्यथा विशेषणविशेष्यभावः इति कथं भवति? सुन्दरः रामः इति यदि उभयोः सुन्दरपदार्थः रामपदार्थः अनयोरुभयोरपि पदार्थयोः पार्थक्येन यदि क्रियायाम् अन्वयः उच्यते तर्हि अनयोः विशेषणविशेष्यभावः यः प्रतीयमानः सः न उपपादितः स्यात्। अन्वयानुरोधेन तत्र वक्तव्यम्। अतः एका व्युत्पत्तिः इति तु अन्यत्र भवतु नाम, परन्तु तत्र तथा यदि स्वीक्रियते अन्वयविरोधः अनुभवविरोधः नाम तत्र विशेषणविशेष्यभावात् उपपादनमपि कर्तुं न शक्यते इत्यापत्तिः। अतः किं वक्तव्यं? विशेषणस्य अभेदसम्बन्धेन विशेष्ये यत्र अन्वयो भवति तत्र विशेषणविशेष्यभावः स्वरसतः वक्तुं शक्यते इति कृत्वा तदन्यथानुपपत्य प्रथमास्थले अथवा तादृशविशेषणविशेष्य वाचकशब्दस्थले अभेदसम्बन्धेन नामार्थान्तरान्वयकल्पनापि दोषाय न भवति इत्यदि उच्यते। अन्यथा पार्थक्येनैव अन्यत्र अन्वयं यदि प्राप्नुवन्ति विशेषणविशेष्यभावः इति व्यवहारः एव नोपपद्येत इत्याद्यापत्तिरस्ति। अतः तत्र तथा अन्वयः न ग्राह्यः। साक्षात् नामार्थस्य नामार्थान्तरे अभेदेन अन्वयः वक्तव्यः। अतः अयं प्रामाणिकः एव। विशेषणविशेष्यभावः इति व्यवहारोन्नीतत्वात् अस्य प्रामाणिकत्वम् इत्यदि उच्यते। द्वितीयं दूषणमुक्तं। तदुत्तरद्वितीयादिविभक्तेरपि साधुत्वार्थकत्वकल्पना। तदुत्तरं नाम विशेषणवाचकद्वितीयादिविभक्तेः तादृशविशेषणवाचकशब्दादनन्तरं विद्यमानाः याः विभक्तयः द्वितीयादिविभक्तिः तासां विभक्तीनां साधुत्वार्थकत्वमपि कल्पनीयं स्यात्। अयमपि दोषः वर्तते। इदानीं प्रथमास्थले एव अयं दोषः इति न, अपि तु किं भवति? सुन्दरं घटं पश्य इत्यत्रापि अयं दोषः अस्ति। सुन्दरस्य भेदसम्बन्धेन घटे अन्वयः वक्तव्यः भवति। तत्र तर्हि द्वितीयाविभक्तेः तत्र साधुत्वार्थकत्वं सुन्दरेण घटेन जलम् इत्यत्र पुनः सुन्दरभिन्नघटेन जलम् आनीतमिति तत्र पुनः सुन्दरपदादनन्तरं विद्यमानानाः तृतीयायाः विभक्तेः अन्यथाकरणं कर्तव्यमित्येवम् अनेकेषु स्थलेषु पुनः श्रमः भवति। द्वितीयादिविभक्तेरपि साधुत्वार्थकत्वं कल्पनीयं स्यात् एतादृश अन्वय यदि स्वीक्रियते। अयमपि दोषः अस्ति इति। यदि पुनः विशेषणविशेष्यभावस्थले समानविभक्त्यन्यथानुपत्य अभेदसंसर्गकतात्पर्यग्राहकत्वेन सार्थक्यमस्ति द्वितीयादीनां विभक्तीनां साधुत्वार्थकत्वमेव, परन्तु विशेषणविशेष्यभावापन्नत्वम् अस्ति। विशेषणस्य विशेष्यस्य यल्लिङ्गं या विभक्तिः यद्वचनं तदेव विशेषणस्य इति नियमानुसारेण तत्र द्वितीयादयः विभक्तयः भवन्ति। अतः तत्र द्वितीयाप्रयोजकं कर्मत्वादिकं न, कर्मत्वादिकं द्वितीयायाः प्रयोजकं न, अपि तु विशेष्य वचनलिङ्गसङ्ख्यादिकमेव तत्र विशेषणपदादनन्तरं विद्यमानायाः विभक्तेः प्रयोजकं भवति इत्येवम्। अतः अस्याः विभक्तेः साधुत्वार्थकत्वम् उच्यते चेदपि श्रमः नास्ति। यथा तत्र विशेष्ये अस्ति तथैव अत्रापि कर्तव्यमिति कृत्वा तथा प्रयोगः कृतः, द्वितीयादिविभक्तेः प्रयोगः कृतः। अतः साधुत्वार्थकत्वेपि दोषो नास्ति इति यदि उच्यते तर्हि दूषणान्तरमुक्तं। प्रकृत्यर्थस्य प्रत्ययार्थे अन्वयव्युत्पत्तेश्च विशेषणवाचकप्रकृतिभिन्नविषयत्वकल्पना इत्येवं गौरवापत्तेः। अयमपि अपरः दोषः।
प्रकृत्यर्थस्य प्रत्ययार्थे अन्वयव्युत्पत्तेश्च प्रकृत्यर्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति प्रत्ययजन्योपस्थितिः विशेषतासम्बन्धेन कारणम् इत्येवं यः कार्यकारणभावः तादृशकार्यकारणभावे किं स्यात् तत्र अयं कार्यकारणभावः व्यापकरूपेण वर्तते। तस्मिन् कार्यकारणभावे प्रकृत्यर्थनिष्ठ इत्यत्र प्रकृतौ विशेषणवाचकप्रकृतिभिन्नप्रकृतिः इत्येवं वक्तव्यम्। नाम किं वक्तव्यं? विशेषणवाचकप्रकृतिभिन्नप्रकृति अर्थनिष्ठप्रकारतानिरूपित तादृशप्रकृत्यर्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शब्दबुद्धित्वावच्छिन्नं प्रति प्रत्ययजन्योपस्थितिः कारणम् इत्येवं विशेषणवाचकप्रकृतिभिन्नविषयत्वकल्पना अस्याः व्युत्पत्तेः प्रकृत्यर्थस्य प्रत्ययार्थे अन्वयव्युत्पत्तेः विशेषणवाचकप्रकृतिभिन्नप्रकृति भिन्नप्रकृतिविषयत्वं विषयकत्वं कल्पनीयमिति कृत्वा गौरवं स्यात् इत्येवम्। अतः तथा तत्र पार्थक्येन अन्वयः एव वक्तव्यः। साक्षात् नीलशब्दार्थस्य घटपदेन सह अन्वयः वक्तुं न शक्यते, भावनायामेव अन्वयः वक्तव्यः इत्येवम् अंशः तत्र दृष्टः अस्ति। व्याख्यानम् एवं प्रथमार्थस्य भावनान्वयनियमस्वीकारे न चैवमित्यस्ति। एवं नाम प्रथमार्थस्य भावनान्वयनियमस्वीकारे आख्यातपदाभावे घटः इत्येतावन्मात्रप्रयोगे घटः नीलः इत्येवम् अत्र आख्यातान्तपदप्रयोगः यदि न कृतः चेत् तस्य प्रथमार्थस्य अनन्वयः स्यादिति शङ्का। तस्य उत्तरं काष्ठैरोदनमित्यादि उच्यते, समाधत्ते काष्ठैः इति। अत्र करणत्वकर्मत्वयोः अन्वयान्यथानुपत्य पचति इत्यादेः अध्याहारेण अन्वयः स्वीक्रियते, तद्वदत्रापि इति भावः। काष्ठैः ओदनं, काष्ठैः इत्यत्र करणत्वम्, ओदनमित्यत्र कर्मत्वं, तयोः अन्वयान्यथानुपपत्ते यथा आख्यातान्तं किञ्चित् अध्याहर्तव्यं भवति पचति इत्यादि, तद् तत्रापि नाम नीलो घटः इत्यादिषु स्थलेषु वक्तव्यमेव इति। अनुशासनशिष्टतया स्थिर्भवन्ति परः प्रथमपुरुषप्रयुज्यमानोऽप्यस्ति इति कात्यायनीय अनुशासनशिष्टतया सुतराम् उपपत्तेः इत्यस्ति। सुतराम् अनुशासनाभावेऽपि कारकाणां भावनान्वयनियमवशात् आख्यातपदमध्याह्रियते। किमु वक्तव्यम् अनुशासनसत्त्वे इति भावः। यदि अनुशासनं नास्ति चेदपि यदि अध्याहारः क्रियते, अनुशासनं वर्तते तर्हि का हानिः, नाम कः प्रश्नः अवश्यं भवति इत्येवम् अभिप्रायः। ननु समानाधिकरणनामार्थयोः अभेदान्वयः इति व्युत्पत्त्या नीलो घटः इत्यादौ नीलः इति प्रथमान्तार्थस्य अभेदेन घटे अन्वयात् प्रथमान्तार्थस्य भावनान्वयव्युत्पत्तिभङ्गः दुर्वारः इत्यतः नीलपदस्यापि इति। समानाधिकरणनामार्थयोः अभेदेन अन्वयः इत्येवं सामान्यतः व्युत्पत्तिरस्ति। तर्हि नीलो घटः इत्यादौ नील इति प्रथमान्तार्थस्य अभेदेन घटे अन्वयः वक्तव्यः तादृशव्युत्पत्तिबलात्। तथा च प्रथमान्तार्थस्य भावनान्वयव्युत्पत्तिभङ्गः भवत्येव। अयं नियमः अपि वर्तते, समानाधिकरणनामार्थयोः अभेदेनान्वयः इति नियमः वर्तते। तन्नियमानुसारेण अत्र व्युत्पत्तिभवदुक्तव्युत्पत्तेर्भङ्गः भवति किल इति चेत् तत्र उच्यते नीलपदस्यापि इति। नीलपदस्यापि वक्ष्यमाणरीत्या नीलगुणे इत्यादि तत्र न घटेन सह अभेदेनान्वयः इत्यत्र तद् उत्तरं भवति वस्तुतः। इदञ्च विशिष्टद्रव्यपरस्य इत्यनेन अन्वयति। नीलपदस्यापि विशिष्टपरस्य गुणविशिष्टद्रव्यपरस्य इत्यत्र सम्बन्धः अस्ति। नैयायिकमतेनाः नीलगुणे इति नीलगुणे नीलत्वजातौ इत्येव उक्तम्। आकृत्यधिकरणसिद्धान्तरीत्या नीलत्वजाताविति लक्षणया गुणबोधकस्य स्वाश्रयलक्षणे यदि गुणे शक्तिः नीलगुणे शक्तिः इति यदि स्वीक्रियते तर्हि तत्र आश्रयलक्षण लक्षितलक्षणे यदि जातौ शक्तिरङ्गीकारे नीलगुणत्वजात्या स्वाश्रयः गुणः, तेन स्वाश्रयः द्रव्यं लक्ष्यते। द्विरेफपदेन लक्षितलक्षणया भ्रमरबोधवत् इति भावः। प्रथमतः शक्यार्थः गुणत्वं, तत्र स्वाश्रयसम्बन्धेन गुणः लक्ष्यते, गुणात् अनन्तरं पुनः स्वाश्रयसम्बन्धेन द्रव्यं लक्ष्यते। स्वाश्रयत्वसम्बन्धेन गुणः, पुनः स्वाश्रयत्वसम्बन्धेन द्रव्यं लक्ष्यते इति।
तत्र दृष्टान्तः दुरेफशब्देन यथा लक्षितलक्षणया भ्रमरबोधः तद्वत् नीलत्वेति तत्र नीलत्वावच्छिन्नगुणविशिष्टद्रव्यपरस्य इत्यस्ति तत्र नीलत्वेति तदवच्छिन्नः यः गुणः नीलत्वावच्छिन्नः यः गुणः तद्विशिष्टं यद्द्रव्यं तत्परत्वं तस्य शब्दस्य अस्ति इत्येवम् तदुत्तरप्रथमोक्तस्य तद्द्रव्यस्यापि इति तादृशनीलपदोत्तरप्रथमाविभक्तिबोधितस्य विभक्तेः प्रातिपदिकस्य यः अर्थः स एव प्रातिपदिकस्य इदानीं लक्षणया द्रव्यमित्यर्थः तर्हि विभक्तेरपि द्रव्यमित्यर्थः तद्द्रव्यस्यापि निरुक्तरीत्या लब्धस्य वस्तुतः घटरूपद्रव्यस्य तद्द्रव्यस्यापि घटेन सह अभेदसम्बन्धेन अन्वयो नास्ति इत्येवं न घटेन सह अभेदेन अन्वयः इति मूले अस्ति नामार्थयोः परस्परमन्वयः न इति मीमांसकसिद्धान्तमाश्रित्याः न घटेन सह अभेदान्वयः इति समानाधिकरणनामार्थयोः अभेदेनान्वयः इति व्युत्पत्तिर्नाभ्युपेयते इति भावः अस्माभिस्तथा न स्वीक्रियते तथा स्वीक्रियते चेत् सर्वेषां नामार्थानां परस्परमन्वयो नास्ति इति मीमांसकानां या व्युत्पत्तिः सा भग्ना भवति इत्येवं तर्हि नीलपदोपात्तार्थस्य कुत्रान्वयः इत्यतः पित्विति अपि तु घटवदेव अस्तीत्याख्यातोपात्तभावनायामेव इति अस्ति तत्र अपि तु सर्वेषां पदार्थानां भावनायामेव अन्वयः इति स्वसिद्धान्तेन घटवदेव इति घटपदोपात्तघटस्य इव इति घटपदोपात्तघटः यथा भावनायाम् अन्वेति तद्वत् अत्र नीलपदे तादृश न घटपदोपात्तघटस्य इति न घटपदोपात्तः घटः स एव घटपदोत्तरप्रथमायाः प्यर्थः घटवदेव नाम घटपदोपात्तघटस्यैव इत्याद्यपेक्षया घटपदादनन्तरं विद्यमानाया प्रथम तदर्थः यः घटः यतोहि घटपदस्य तात्पर्यग्राहकत्वमेव अस्ति अतः उत्तरकाले विद्यमानाया प्रथम तादृशप्रथमया बुध्यमानः यः घटः सः यथा भावनायाम् अन्वेति तद् तत्र एतत् प्रथमोक्तस्य नीलः इत्यत्र प्रथमविभक्ते उक्तस्य नीलविशिष्टद्रव्यस्यापि भावनायामेव अन्वयः इति सर्वसम्मतत्वात् तस्य दृष्टान्तत्वं सर्वैः एवमेव स्वीक्रियते नैयायिकैः तथा न स्वीक्रियते भवतापि वैयाकरणैः तथा स्वीक्रियते इत्येवम् एकव्युत्पत्त्यैव शाब्दबोधोपपत्तेः इत्यस्ति एकव्युत्पत्त्यैव इत्यस्य सुबर्थप्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति आख्यातपदजन्योपस्थितिः कारणम् इत्येकव्युत्पत्त्या एव सुबर्थप्रकारक सर्वे लिङ्गसङ्ख्या व्यतिरिक्ताः ये सुबर्थाः तेषां सर्वेषामपि भावनायामेव प्रकारत्वम् इत्येवं यस्मान् नियमः अस्ति तादृशनियमानुसारेण अयं कार्यकारणभावः उक्तः सुबर्थलिङ्गसङ्ख्या व्यतिरिक्त सुबर्थप्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति आख्यातपदजन्योपस्थितिः कारणम् इति या एका व्युत्पत्तिः तदनुसारेण इदं सर्वम् अस्माभिः उच्यते इति शाब्दबोधोपपत्तेः इति तथा च नीलो घटः इत्यादौ नीलाभिन्नो घटः इति न अभेदबोधः किन्तु नीलघटपदार्थयोः उभयोरपि पृथगेव आख्यातार्थान्वयेन नीलवृत्तिसत्ताश्रयत्वं घटवृत्तिसत्ताश्रयत्वमिति पृथक् पृथगेव शाब्दबोधः पृथक् नाम शाब्दबोधः एकः एव शाब्दबोधे तावत् नीलसत्ताश्रयत्वं नीलवृत्तिघटवृत्ति च इत्येवं भवति इति बोधः नीलोऽस्ति घटोऽस्ति इति च योजना कार्ये इति भवः तत्र एवं योजना नापेक्षते नीलोऽस्ति घटोऽस्ति इति न आश्रयत्वं नीलवृत्ति घटवृत्ति सत्ताश्रयत्वं नीलवृत्ति घटवृत्ति च इत्येवम् भावः इतरथा निरुक्तार्थ अस्वीकारे इतरथा विशेषणवाचकनामार्थस्य इत्यादि इतरथा नाम निरुक्तः अर्थः इदानीं यथा प्रतिपादनं कृतं तथा यदि न स्वीक्रियते चेत् इति समानाधिकरणनामार्थयोरभेदान्वयः इति व्युत्पत्त्यभिप्रायेण विशेषणवाचके इति समानाधिकरणनामार्थयोरभेदेनान्वयः इति या व्युत्पत्तिरस्ति तदभिप्रायेण यदि भवद्भिः अन्वयः स्वीक्रियते तर्हि विशेषणवाचकनामार्थस्य अभेदसम्बन्धेन नामार्थान्तरान्वयः कल्पनीयः स्यात् इत्येवं दूषणमुक्तम् कल्पना अपूर्वतया इयं काचन व्युत्पत्तिः कल्पनीया स्यात् तदुत्तर नीलङ्घटमान इत्यादि विशेषणवाचकपदोत्तरद्वितीयेत्यर्थः तदुत्तरद्वितीयादीनां साधुत्वार्थकत्वमिति द्वितीयं दूषणं भक्तेरपि साधुत्वार्थकत्वकल्पना इति तदुत्तरं नाम तादृशविशेषणवाचकपदोत्तरकाले विद्यमानाय द्वितीय नीलङ्घटमान इति वाक्यं स्वीक्रियते चेत् विशेषणवाचक पदमस्ति नीलपदं तदुत्तर विद्यमानविभक्तिः द्वितीया विभक्तिः अम् इति
तस्याः साधुत्वार्थकत्वं स्यादित्येवम्। आदिना नीलेन घटेन जलमाहर इत्यादौ तृतीयादेर्ग्रहणम्। साधुत्वार्थकत्वेति एषा अनुभवविरुद्धा अनुशासनरहिता च इति भावः। अनुभवविरुद्ध अनुशासनरहिता नाम विशेषतः तत्र अनुशासनं किञ्चित् न वर्तते। विशेषणस्य यल्लिङ्गं या विभक्तिः इत्यादि भवतु तावतापि तत् कर्मत्वमभिप्रेत्यापि वक्तुं शक्यते इत्येवम्। गौरवान्तरमाह प्रकृत्यर्थस्य इति। प्रकृत्यर्थस्य प्रत्यार्थे अन्वयस्य सार्वत्रिकस्य विशेषणवाचकप्रकृतिभिन्नत्वेन सङ्कोचः कर्तव्यः इत्यतिगौरवम्। प्रकृत्यर्थः प्रत्यार्थे अन्वयति इत्यत्र विशेषणवाचकप्रकृतिभिन्नप्रकृतिः तदर्थस्य प्रत्यार्थे अन्वयः इत्येवं सङ्कोचः कर्तव्यः इति अधिगौरवम्। अनेकानि दूषणानि भवन्मते वर्तन्ते। अस्मिन्मते तु न किञ्चित् बाधकम् इति भावः। अस्मिन्मते अयं दोषो नास्ति इति। इत्येवं रूपेण अत्र व्याख्यानं दृष्टम्। तदुत्तरकाले पुनः मूलः नीलगुणस्य घटे भानोपपत्तिः। तर्हि नीलगुणस्य घटेन सह अभेदान्वयानुभवः न स्यात्। नीलो घटः इत्यत्र नीलरूपं घटे प्रतीयते तादृशबोधो न स्यात् किल इति शङ्कायां तत्र शङ्का तद्वारणं च। न च नीलघटयोः अभेद अनुभवानुरोधेन गौरवाङ्गीकरणमपि न दोषः इति वाच्यम्। प्रथमाद्वयार्थस्य नीलगुणविशिष्टस्य घटस्य च कर्तृतासंसर्गेण शाब्दबोधे भावनाविशेष्यके जाते पश्चात् घटस्य परिच्छेदकीभूतगुणापेक्षायां गुणविशिष्टस्य च जात्यपेक्षायां मानसः अभेदानुभवः इति पार्ष्ठिकबोधमादाय अनुभवोपपत्तेः। सामान्यतः नीलो घटः इत्यादिषु स्थलेषु अस्ति इत्यध्याहारः भवतु अवा भवतु उभयथापि अनयोः अभेदान्वयः अस्ति, अभेद अनुभवः वर्तते। नीलरूपं घटवृत्ति इत्यभेदानुभवः वर्तते। तादृश अभेद अनुभवानुरोधेन उक्तं यद्यद्दूषणं तत् सर्वं फलमुखत्वेन वारयितुं शक्यते। फलमुखगौरवं न दोषाय इति वर्तते। अतः एतादृश अङ्गीकरणं दोषाय न भवति इत्येवम् इति शङ्का भवति। गौरवाङ्गीकरणमपि न दोषः इति शङ्का। यतोहि सर्वलोकसिद्धः अयम् अनुभवः नीलः घटः अस्ति इत्यादिषु नीलरूपं घटे एव वर्तते। नीलघटयोरभेद अनुभवः भवति इति। अतः तादृश अनुभवानुरोधेन एवं व्युत्पत्त्यन्तरं कल्प्यते चेदपि फलमुखानुरोधेन दोषाय न भवति किल इति चेत् तत्र उच्यते उत्तरमुच्यते अस्माभिरन्यथापि अभेदानुभवः वक्तुं शक्यते इति। कथं? प्रथमाद्वयार्थस्य नीलगुणविशिष्टस्य घटस्य च कर्तृतासंसर्गेण शाब्दबोधे भावनाविशेष्यके जाते। वयं प्रथमाद्वयार्थस्य नीलः घटः इत्यत्र प्रथमाद्वयमस्ति। नीलपदादनन्तरं घटपदादनन्तरं तदर्थ तत्र नीलपदादनन्तरं विद्यमानायाः प्रथमायाः नीलगुणविशिष्टं द्रव्यमर्थः घटपदोत्तरविद्यमान प्रथमायाः घटः अतः नीलगुणविशिष्टस्य घटस्य च इति अर्थद्वयं। तयोः अर्थयोः कर्तृतासंसर्गेण शाब्दबोधे भावनाविशेष्यके जाते। भावना तादृशघटकर्तृका नीलगुणविशिष्टकर्तृका च इत्येवं शाब्दबोधो भवति। तादृशभावना नाम आश्रयत्वं सत्ताश्रयत्वरूपभावना तद्विशेषकशाब्दबोधो भवति। पश्चात् घटस्य परिच्छेदकीभूतगुणापेक्षा वर्तते। घटस्य द्रव्यत्वात् परिच्छेदकीभूतगुणापेक्षा अस्ति। गुणविशिष्टः नीलगुणविशिष्टं किञ्चित् लक्षितं तस्य जात्यपेक्षा विशेषाकाङ्क्षा वर्तते। अतः जात्यपेक्षायां मानसः अभेदानुभवः इति पार्ष्ठिकबोधमादाय अनुभवोपपत्तेः। अभेदानुभवः उपपादयितुं शक्यते परन्तु सः पार्ष्ठिकबोधमादाय अस्माभिरुपपाद्यते इति। यथा वह्निमान्नव इत्यस्माद् वाक्यात् संशयः भवति इति। सामान्यतः वह्निमान्नव इत्यस्माद् वाक्यात् संशयो जायते इति सामान्यतः लोके अनुभवसिद्धं। परन्तु तत्र शब्दस्य निश्चयमात्रजनकत्वमिति स्वभावः इति काचन व्युत्पत्तिरस्ति। तादृशव्युत्पत्त्यनुसारेण जायमानोऽपि संशयः मानसः इत्येव स्वीक्रियते न तु शाब्दबोधः। शाब्दबोधस्य संशयात्मकत्वं वक्तुं न शक्यते इति। यथा तादृश कृते यथा नीलघटयोः अभेदानुभवः सर्वलोकसिद्धः तथापि तस्य मानसविषयत्वं स्वीक्रियते इत्यत्र दृष्टान्तः उच्यते। वह्निमान्नव इत्यस्माद् वाक्यात् संशयः सर्वेषां तत्र भवति। तादृशवह्निमान्नव इत्यादि नाम येषां तथा विशेषतः निर्णयो नास्ति तेषां तु संशयः भवति।
तत्काले तु शाब्दबोधः संशयात्मकः इति किमर्थं न स्वीक्रियते इति चेत् काचन अन्या व्युत्पत्तिरस्ति, शब्दः निश्चयमात्रं जनयति इति। अतः तादृशव्युत्पत्तेर् भङ्गः मास्तु इत्येतदर्थं किम् इति स्वीक्रियते, संशयः मानसः इति यथा स्वीक्रियते तद्वदत्रापि अभेदानुभवः मानसः इति स्वीकर्तुं शक्यते। तदर्थं च पूर्वकृतव्युत्पत्तेर्भङ्गः कर्तव्यः इत्यादि निर्बन्धः नास्ति इत्येवम्। अग्रे व्याख्यानं नैयायिकः पर्यनुयुङ्क्ते नृजेते अभेदानुभवानुरोधेन नीलाभिन्नो घटः इति सर्वानुभवसिद्ध अभेद अनुभवानुरोधेन सर्वेषां तथा अभेदानुभवः कीदृश अभेदानुभवः नीलाभिन्नो घटः इत्यभेदानुभवः अस्ति नीलो घटः इत्यस्माद् वाक्यात् तदनुरोधेन गौरवाङ्गीकरणमपि न दोषः गौरवाङ्गीकरणमपि न दोषः इति अनुभवस्य अपलपयितुम् अशक्यत्वादिति भावः अनुभवः अन्यथा युक्तं न शक्यते इति प्रश्नः प्रथमाद्वयार्थस्य विशेषणविशेषवाचकप्रथमाद्वयार्थस्य विशेषणविशेषवाचकपदादनन्तरं विद्यमानं यत् प्रथमाद्वयं तदर्थस्य प्रथमार्थः नीलगुणविशिष्टद्रव्यं विशेषणार्थः घटस्य विशेष्यस्य एतादृशप्रथमाद्वयार्थस्य इत्येवम् भावनाविशेषके इति कर्तृतासंसर्गेण नीलगुणविशिष्टवती भावना तत्सम्बन्धेन नाम कर्तृतासंसर्गेण घटविशिष्टा भावना इति प्राथमिकबोधो जायते कारकाणां भावनान्वयनियमात् नाम तादृशसत्ताश्रयत्वं घटकर्तृकं नीलगुणविशिष्टकर्तृकम् इत्येवं बोधो भवति इति अभेदानुभवस्य तर्हि का गतिः लोके यदु अनुभूय नाम लोके यत् भवति का गतिः इति चेत् पश्चात् घटस्य परिच्छेदकम् इत्यादि निर्गुणस्य द्रव्यस्य अभावादः परिच्छेदकी भूतः घटः अन्वितश्चेत् पुनः गुणाकाङ्क्षा भवति कीदृशः गुणः यतोहि तत्र निर्गुणं द्रव्यं स्थातुं न भवति ज्ञातुं च न शक्यते इत्येवम् अतः परिच्छेदकी भूतगुणापेक्षा अस्ति गुणविशिष्टस्य द्रव्यस्य तत्र गुणविशिष्टस्य जात्यपेक्षा गुणविशिष्टं किम् इति चेत् द्रव्यं तस्य जात्यपेक्षा वर्तते विशेषाकाङ्क्षा वर्तते इत्येवम् अनुभवोपपत्तेः अभेदानुभवः अन्यथापि उपपादयितुं शक्यते इति नीलाभिन्नो घटः इत्यनुभवः उपपद्यते अनुभवः उपपादयितुं शक्यते मानसबोधमादाय एवञ्च अरुणैकहायिनी न्यायेन विशेषणविशेषयोः उभयोरपि पृथक् भावनायामेव अन्वयः मानसबोधमादाय अभेदानुभवः उपपद्यते एवम् उपपादयितुं शक्यते अरुणैकहायिनी न्यायः आनीतः यथा अरुण्यस्य करणत्वेन भावनायामन्वयः एकहायन्यादीनामपि तथैव करणत्वेनैव भावनायामन्वयः आरुण्यं तु गवि अन्वयति इति तु पार्ष्टिकबोधवेलायाम् अवगम्यते मानसबोधवेलायाम् अवगम्यते सः विधि नाम तादृश वैधबोधे सः न विषयः इत्येवं वदन्ति द्वितीयान्तस्थले तु एवं स्वीकर्तुं न शक्यते भावनायाः एककर्मकत्वभङ्गाबद्धे सार्थक्येन अन्वयः इत्यादि तु वक्तुं न शक्यते निरूपितं च एतत् प्राप्तोच्छम् पूर्वं यथा अयमंशः उक्तः घटं पटञ्चानय इत्यादिषु स्थलेषु नीलं घटमानय इत्यादिषु स्थलेषु विशेषतः विचारः पूर्वं कृतः अतः द्वितीयास्थले तु एवं पार्थक्येन अन्वयः इति वक्तुं न शक्यते तदतिरिक्तेषु सर्वेष्वपि स्थलेषु एवं निरूपणं युज्यते एव इति तदुत्तरकाले अरुणैकायन्योः अभेदभानप्रकारः कीदृशः इति विचारः तदग्रिमकक्षायां पश्यामः नमस्कारः